ॐ नमः शिवाय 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 अथ चन्द्रशेखराष्टकम् चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमज् च्युदाननसायकं क्षिप्रदद्गपुरत्रयन्त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् चनजातपावकदद्गमन्मथ विग्रहं भस्मदद्गकलेवरं भवनाशनं भयमव्ययं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै वारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचन पूजिताङ्ग्रिसरो देवसिरङ्गशीकरसिक्तशुभ्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसकं भवाक्षहरम्भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकळेवरम् क्ष्वेड नीलगलं परश्वधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणां दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलागसङ्गनिभर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमहम् भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनु उत्तमं सोमवारि न बुहुताश न सोमपानिलखाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविदायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेष लोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथमः समन्वितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः शिवसन्निधौ यत्र कुत्र च यः पठेन्न हितस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पथमाधरुं चन्द्रशेखर एव तस्य ददातिमुक्तिमयत्नतः इति श्रीमार्कण्डेय मुनिप्रणीतम् चन्द्रशेखराष्टं सम्पूर्णम् आत्मात्वं गिरिजामतिः सहचराः प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणा विधिः स्तोत्राणि सर्वागिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् परचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमहितमं वा सर्वमेतत्क्षमस्व जय जय करुणाभ्ये श्रीमहादेव शंभो Om um, tat sat Om um, tat sat Om um, tat sat